श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ पंचोदशोऽध्याय। श्रीभगवानुवाच ऊर्ध्वमूलमधः शाखम् अस्वस्थं बाहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अधश्चोर्ध्वं प्रसुतास्तस्य शाखा गुणप्रविद्धा विषयप्रवाला अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धिनी मनुष्यलोके न रूपमस्येह तथोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अस्वस्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन छित्त्वा ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निर्वर्तन्ति भुवः तमेव चाद्यं पुरुषं प्रपद्ये ततः प्रवृत्ति प्रसिता पुराणी निर्माणमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामा द्वन्द्वैर्विमुक्ता सुखदुःखसङ्गैर्गच्छन्तमूढापपदमव्ययन्त न तद्भासते सूर्यो न शशाङ्को न पावक न यद्गत्वा न निर्वर्तन्तो तद्धाम परमं मम तद्धाम परमं मम। ममैवांसो जीवलोके जीवभूतस्य सनातन मनस्य षष्ठानीन्द्रियाणि प्रकृते स्थानि कर्षति शरीरं यद्वाप्नोति यच्चाप्युतक्रामतीश्वर घृतवैतानि संयाति वायुर्गन्धानिवासयात् श्रोत्रज्ञचक्षुष स्वर्णं च रसनं ज्ञानमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रमामन्तं स्थितं वापि उज्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषा यतन्तो योगिश्चैनं पश्चान्तमन्यवस्थितं यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त चेतसा यदादित्यगतं तेजो जगद्भाससतेऽखिलं यच्चन्द्रमसि यचाग्नो ततेजो बुद्धिमामकम् मामाविश्य च भूतानि धारयाम्यहमोजसा उष्णामि चौषधी सर्वास सोमो भूत्वा रसात्मक अहं वैश्य नरो भूतं प्राणिनां देहमाश्रिता प्राणापान समायुक्तः पचामन्यज्ञ चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टो मतस्य स्मृतिर्ज्ञानं पूर्णज्ञ च वैदेश सर्वैरहमेव वेद्यो वेदान्तकृदेव दविदेव चाहं दागुण्यो पुरुषो लोके क्षराक्षरेव च क्षरस्य सर्वाणि भूतानि कुटोस्थोऽक्षर उच्यते उत्तमः पुरुषोत्तमः परमात्मेयुदाहित यो लोकत्रयमाविश्य विभतर्वय ईश्वर यस्माक्षरमतीतोऽहम् अक्षरादपि चोत्तम अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तम यो मामेव सम्मूढो जानाति पुरुषोत्तमं स सर्वविद भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ एतद्बुद्ध्वा बुद्धिमान् स्यात्
प्रीतपितस्य भारत। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे पुरुषोत्तम योग नाम पंचव्यदशोऽध्याय। ॐ श्रीकृष्णार्पणमस्तु। ॐ श्रीहरे नमः। ॐ श्रीहरे नमः। ॐ श्रीहरे नमः।